प्रसीद मे महालक्ष्मि महाशिवे अजला भव सुप्रीद सुस्थिरा भवमद्गृहे यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथामत्पवने तिष्ठ स्थिरं श्रीविष्णुना सह सुवर्णवृद्धिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूतिवृद्धिं कुरु मे गृहे श्री सौभाग्यवृत्तिं कुरु मे गृहे श्री प्रसीद मे महालक्ष्मि सुप्रसीदमहाशिवे अचला भव सुप्रीदा सुस्थिरा भवमद्गृहे यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मत्पवने तिष्ठ स्थिरं श्रीविष्णुना सह सुवर्णवृत्तिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूतिवृद्धिं कुरु मे गृहे श्री सौभाग्यवृद्धिं कुरु मे गृहे श्री प्रसीद मे महालक्ष्मि सुप्रसीदमहाशिवे अजला भव सुप्रीता सुस्थिरा भवमद्गृहे यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सुवर्णवृद्धिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूतिवृद्धिं कुरु मे गृहे श्री सौभाग्यवृत्तिं कुरु मे गृहे श्री प्रसीद मे महालक्ष्मि सुप्रसीदमहाशिवे महाशिवे, भव सुप्रीद सुस्थिरा भवमद्गृहे यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मत् ष्ट स्थिरं श्रीविष्णुना सह सुवर्णवृद्धिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूतिवृद्धिं कुरु मे गृहे श्री सौभाग्यवृत् िं कुरु मे गृहे श्री प्रसीद मे महालक्ष्मि महाशिवे अचला भव सुप्रीदा सुस्थिरा भवमद्गृहे यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मत्भवने तिष्ठ स्थिरं श्रीविष्णुना सह सुवर्णवृत्तिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री कुरु मे गृहे श्री सौभाग्यवृत्तिं कुरु मे गृहे श्री प्रसीद मे महालक्ष्मि सुप्रसीदमहाशिवे अचला भव सुप्रीदा सुस्थिराभवमद्गृहे यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह सुवर्णवृत्तिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूतिवृद्धिं कुरु मे गृहे श्री सौभाग्यवृद्धिं कुरु मे गृहे श्री प्रसीद मे महालक्ष्मि सुप्रसीदमहाशिवे अचला भव सुप्रीदा सुस्थिरा भवमद्गृहे यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सुवर्णवृद्धिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूतिवृद्धिं कुरु मे गृहे श्री सौभाग्यवृत्तिं कुरु मे गृहे श्री प्रसीद मे महालक्ष्मी सुप्रसीद महाशिवे भव सुप्रीदा सुस्थिरा भवमद्गृहे यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह सुवर्णवृद्धिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूतिवृद्धिं कुरु मे गृहे श्री सौभाग्यवृत्तिं कुरु मे गृहे श्री